श्री परमात्मने नमः। अथ द्वादशोऽध्यायः। ઓમ મહિમના વાણિયા આજે અધ્યાય 12ના શ્લોક 1-10 રજૂ કરવા જઈ રહ્યો છું. અર્જુન ઉવાચ એવં સતતયુક્તાયે ભક્તા સ્વામ પર્યુપાસતે યે ચાપ્યક્ષરમવ્યક્તં તેષાં કે યોગવિત્તમા. શ્રી ભગવાનુવાચ મય્યાવેશમનો ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास् ते मे युक्तः मामताः. ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्ये च कूटस्थमचलं ध्रुवं सन्नियम्यद्रियग्रावं सर्वत्र समभूतया ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ताय गतिर्दुःखं देहदप्तिरवाक्षते. ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन माध्यायन्त उपासते तेषामसमुद्धर्ता मृत्युसंसारसागरात्. भवामि न चिरात् पार्थ मय्यावेशतचेतसां मय्येव मनादत्स्व मयि बुद्धिं निवेशय. निवसिष्यसि मय्येव अत ऊर्ध्वः निःसंशय. अत चित्तं समादातुं न शक्नोषि मयि स्थिरम्. अभ्यासे योगेन ततो मामिच्छाप्तं धनञ्जय. अभ्यासेऽभ्यसमर्थोऽसि मत्कर्मो परमो भव. मदर्थमापि कर्माणि कुर्वन् सेऽभ्यसमाप्यसि.